दशक 15 नारायण अखिल गुरु भगवन् नमस्ते सर्वत्र गोविंद नाम संकीर्तनम गोविंद गोविंद मतिरिह गुणसक्ता बन्धकृतेष्वसक्ता त्वमृतकृतु परं धे भक्तियोगस्तु शक्तिं मदहनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यैन्यगादिः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतानि अपि हृदपि दशाक्षी पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्याः कपिलतनुरिति त्वं देवहूत्यैन्यगादिः प्रकृतिगतगुणौघैः नाज्यते पुरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वा लोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यैन्यगादिः विमलमतिरुपात्यैः आसनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यैन्यगादिः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोघा प्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यैन्यगादिः अहह बहुलहिंसा सञ्चितार्थैकुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतैः गृहसक्तो यातनामय्यभक्तः कपिलतनुरिति त्वं देवहूत्यैन्यगादिः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यं पुनरपि बत मुह्यात्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यैन्यगादिः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतिति काले दक्षिणाद्वोपगामी मयि निहितमकामं कर्म तु दक्पथार्थं कपिलतनुरिति त्वं देवहूत्यैन्यगादिः इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्यां परम किमु बहुक्त्या त्वत्पादाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेशां त्वय्युपाधत्स्वभक्तिं नारायण अखिल गुरु भगवन् नमस्ते सर्वत्र गोविंद नाम संकीर्तनम गोविंद गोविंद।